नमस्कारः मित्राणि PSS के केवञ्चन पक्षतः स्वागतं विहरामि अहं गणेशः। मित्राणि अद्यतन अस्माकं प्रसङ्गः अस्ति हैदराबाद् विश्वविद्यालयस्य 2019 तमवर्षस्य PG स्नातकोत्तरों प्रवेशिकापरीक्षायाः प्रश्नपत्रस्य समाधानम्। मित्राणि, तर्हि अवश्यमेव अद्य हैदराबाद् विश्वविद्यालयस्य 2019 तमवर्षस्य PG प्रवेशिकापरीक्षायाः समाधानं पत्रम् उपस्थापनं करिष्यामि। ततः पूर्वमहं निवेदयामि यदि भवन्तः अस्माकं PSS के केवञ्चन यूट्यूब् चैनल सब्स्क्राइब न कृतवन्तः तर्हि मित्राणि कुर्वन्तु, यतोहि अस्माकं कार्यकर्तॄणां कृते उत्साहः वृद्धिर्भविष्यति। अतः मम आशयः सर्वे सब्स्क्राइब कुर्वन्तु इति। तर्हि मित्राणि विलम्ब कथम्, आगच्छन्तु प्रश्नपत्रं पश्यामः। पश्यन्तु अत्र एंट्रेंस एग्जामिनेशन 2019 MA संस्कृत स्टडीज आर्टिकल अत्र अस्ति। टाइम अस्ति 2 hours, मार्क मैक्सिमम मार्क अस्ति अत्र 100 मार्क। हॉल टिकेट नंबर अत्र एव दास्यन्ति। इंस्ट्रक्शन अस्ति राइट योर हॉल टिकेट एवं पश्यन्तु। The question paper contains 100 objective question. 1 mark is there is negative mark. 0.33 is rank question. तर्हि पश्यन्तु प्रतिवर्ष एव किं भवति, इंस्ट्रक्शन तु भिन्ना भवति एव, परन्तु अस्माकं प्रसङ्गः किं प्रश्नपत्रस्य समाधानं। तर्हि आगच्छन्तु प्रश्नपत्रं के प्रश्नाः सन्ति वयं पश्यामः। मित्राणि पश्यन्तु अत्र प्रथम प्रश्नरूपेण अयं प्रश्नः आयाति। who is the author of कादम्बरी? Who is the author of कादम्बरी? ऑप्शन A श्रीहर्ष, ऑप्शन B कालिदास, ऑप्शन B माघ, ऑप्शन D बाण। तर्हि समुचितम् उत्तरम् अत्र वर्तते ऑप्शन D बाणः। बाणो हि द ऑथर ऑफ कादम्बरी। तथैव प्रश्न नंबर 2 अस्ति अधनिर्दिष्टेषु वर्णेषु कथं दन्तवर्णः कः? तर्हि ऑप्शन A कः, ऑप्शन B एडः, ऑप्शन C टः, ऑप्शन D तालव्यसः। तर्हि सूत्राणि च सन्ति अकुह विसर्जनीयं कंठ इचुजसनं तालु ऋतुलसनं मूर्धा ऋतुलसनं दन्ता। तर्हि ऋतुलसनं दन्ता, तर्हि ऑप्शन बी समुचितम् उत्तरम्, ऑप्शन बी। तथा प्रश्न नंबर 3 अस्ति टू व्हिच फैमिली डज नॉट संस्कृत बिलोंग्स? टू व्हिच फैमिली डज संस्कृत बिलोंग? To which family does Sanskrit belong? Option A Indo-European, option B Dravidian, option C Indo-Asiatic, option D Germanic. तर्हि समुचितम् उत्तरं वयं पश्यामः। ऑप्शन A Indo-European family does Sanskrit belongs, ऑप्शन ए। तथा प्रश्न नंबर 4 अस्ति हु इज द ऑथर ऑफ निरुक्ता? हु इज द ऑथर ऑफ निरुक्ता? ऑप्शन ए पाणिनि, ऑप्शन बी पतंजलि, ऑप्शन सी साकल्य, ऑप्शन डी यास्कः। ऑप्शन ए पाणिनि, ऑप्शन बी पतंजलि, ऑप्शन सी साकल्य, ऑप्शन डी यास्कः। तर्हि समुचितम् उत्तरं कस्य वा? यास्कस्य निरुक्तः ग्रन्थः, अतः ऑप्शन डी समुचितम् उत्तरम्, ऑप्शन डी। ऑप्शन डी समुचितम् उत्तरम्। प्रश्न नंबर तथैव 5 अस्ति हाउ मेनी वेदांगस आर? हाउ मेनी वेदांगस आर? तर्हि वेदांगस्य भूमिका अपि अस्ति। अतः ऑप्शन ए 6, ऑप्शन बी 8, ऑप्शन सी 4, ऑप्शन
डी 14। तर्हि समुचितम् उत्तरं सर्वे जानन्ति षड्वेदाङ्गाः सन्ति शिक्षा व्याकरण निरुक्त छन्द ज्योतिष शिक्षा कल्प व्याकरण निरुक्त ज्योतिष 6 गोटी वेदांग शिक्षा पादौ तु छन्दौ पादौ तु वेदस्य हस्तौ कल्पतु पठ्यते ज्योतिषमयनं चक्षु निरुक्तं श्रुतम् उच्यते। तर्हि सही सूक्ति को मन रखिबा उचित। तर्हि एव एकः श्लोकः विद्यते छन्दौ पादौ तु वेदस्य हस्तौ कल्पतु पठ्यते ज्योतिषमयनं चक्षु निरुक्तं श्रुतम् उच्यते। तर्हि षड्वेदाङ्गाः सन्ति शिक्षा कल्प व्याकरण निरुक्त छन्द ज्योतिषः। तर्हि ऑप्शन ए समुचितम् उत्तरं। हाउ मेनी वेदांगास? Which of the following is not a vikriti in Vedic reaction? Recitation. तर्हि ऑप्शन ए घानपाठ, घानपाठ, जातपाठ, ऑप्शन सी सुक्तपाठ, ऑप्शन बी धावज पाठ। तर्हि समुचितम् उत्तरम् अत्र वयं पश्यामः ऑप्शन सी सुक्तपाठ। सुक्तपाठ समुचितम् उत्तरम्। प्रश्न नंबर 7 पश्यन्तु अत्र दशाननः पदस्य विग्रह वाक्यं किम्? दशाननः पदस्य विग्रह वाक्यं किम्? ऑप्शन ए दश आननानि जेन सह, ऑप्शन बी दश आननानि जस्मै सह, दशश्च आनन च यः सह। ऑप्शन डी पश्यन्तु अत्र ऑप्शन डी अस्ति दश आननानि यस्य सह। दशाननः पदस्य विग्रह किं? समुचितम् उत्तरं वयं अत्रैव ऑप्शन डी। ऑप्शन डी समुचितम् उत्तरम्। तथैव 8 नंबर प्रश्नं पश्यामः। चूज द करेक्ट कंपाउंड फॉर अधीत व्याकरणं जेन सह। चूज द करेक्ट कंपाउंड फॉर द अधीतं व्याकरणं जेन सह। ऑप्शन ए अधीत व्याकरणः, ऑप्शन बी अधीता व्याकरण, ऑप्शन सी अधीत व्याकरणः, ऑप्शन डी व्याकरण अधीतः। तर्हि समुचितम् उत्तरम् अत्र वर्तते ऑप्शन सी अधीत व्याकरण जेन सह। ऑप्शन सी समुचितम् उत्तरम् अधीत व्याकरणः। तथैव प्रश्न नंबर 9 अस्ति पश्यामः। Which of the following mathematical concepts are found Pingala's Chandasastras? Which of the following mathematical concepts are found in the Pingala's Chandasastra? Option A Pascal's triangles, option B binomial sufficient coefficient. पश्यन्तु ऑप्शन सी both of above, option D none of the above. तर्हि which of the following mathematical concepts are found in Pingala Chandasastra? समुचितम् उत्तरम् अत्र पश्यन्तु ऑप्शन सी binomial और Pascal triangles. A B समुचितम् उत्तरम्। मैथमेटिकल पिंगला छन्दशास्त्रम् आधार्य एव ए बी अस्ति, अतः सी समुचितम् उत्तरम्। वेरियस ऑप्शन क्षमतां प्रश्न नंबर 10 अस्ति। Various types of infinitives are found in option A Jain mathematics, option B Aryabhata's works, option C Bhaskaracharya's works, option D Varahamihira's works, option A Jaina mathematics, option B Aryabhata's work, option C Bhaskaracharya works, option D
वराहमिहिरस्वार्। तर्हि समुचितम् उत्तरं वयं वक्तुं शक्नुमः। समुचितम् उत्तरं रूपेण स्वीकुर्मः ऑप्शन ए, जैन मैथमेटिक्स। तथैव प्रश्न नंबर 11 पश्यामः। वेदव्यासः had taught यजुर्वेदः। कः एव वेदव्यासः यजुर्वेदं कं पाठितवान्? ऑप्शन ए जैमिनी, ऑप्शन बी वैशंपायन, ऑप्शन सी पैड़, ऑप्शन डी सुमंतः। ऑप्शन ए जैमिनी, ऑप्शन बी वैशंपायन, ऑप्शन सी पैड़, ऑप्शन डी सुमंतः। तर्हि समुचितम् उत्तरम् अत्र वेदव्यासः had taught यजुर्वेद टु वैशंपायन। ऑप्शन बी समुचितम् उत्तरम् 11। तथैव प्रश्न नंबर 12 अस्ति तत्त्वमसि। तत्त्वमसि तत्त्वमसि इज ए डैश। निषेध वाक्यम, विविध वाक्यम अथवा आद वाक्यम, ऑप्शन डी महावाक्यम। तर्हि समुचितम् उत्तरं वयं वक्तुं शक्नुमः, समुचितम् उत्तररूपेण स्वीकर्तुं शक्नुमः। ऑप्शन डी महावाक्यम अस्ति तत्त्वमसि। Person number 13. What is the articulations place of E? What is the articulations place of E? Option A kantha, option B oष्ठो, option C तालु, option D मूर्धा। सर्वे जानन्ति अकुह विसर्जनीयं कण्ठ इचु जसनं तालु। तर्हि what is the articulations place of E? वयम् उत्तरणं स्वीकर्तुं शक्नुमः। समुचितम् उत्तरं रूपेण तालुः। तालु। ऑप्शन सी समुचितम् उत्तरम्। तथैव प्रश्न नंबर 14 चतुर्दश प्रश्न अस्ति निरक्षीर विवेक तु हंसः हंसवकवकः। Mark the correct gist of the sentence. निरक्षीर विवेके तु हंसा हंसवकः वकः। Mark the correct gist of the sentence. ऑप्शन ए हंसस्य वकस्य वर्णः श्वेतः भवति। ऑप्शन बी हंसः वकः समानौ तत्र कोऽपि भेदः नास्ति। ऑप्शन सी हंस क्षीरं पिबति वकः जलं पिबति। ऑप्शन डी दुग्धं जलयोर्मध्ये किं दुग्धं किं जलम् इति विवेकपूर्ण नियने एव हंसस्य वकस्य भेदः। ऑप्शन ए हंसस्य वकस्य वर्णः श्वेत। ऑप्शन बी हंसः वकश्च समानौ तत्र कोऽपि भेदः नास्ति। ऑप्शन सी हंसः क्षीर पिबति वकः जलं पिबति। ऑप्शन डी दुग्धं जलमध्ये किं दुग्धं किं जलम् इति विवेकपूर्ण निर्णये एव हंसस्य वकस्य भेदः। तर्हि समुचितम् उत्तरं वयं अत्र स्वीकुर्मः। ऑप्शन डी दुग्ध जलर मध्ये किं दुग्धं किं जलम् इति विवेकपूर्ण निर्णये एव हंसवकस्य भेदः। पंचदश प्रश्नं वयं पश्यामः। ख in the Indian mathematics is used for the number. Kho in Indian mathematics is the used for the number. Option A 0, option B 1, option C infinity, option D none of the above. Option A 0, option B 1, option C infinity, option D none of the above. समुचितम् उत्तरं ख in Indian mathematics use for the number। वयम् उत्तरं स्वीकुर्मः। ऑप्शन ए बहुत महत्वपूर्ण प्रश्नः अस्ति। खो in Indian mathematics is used for number of A। तथैव 16 प्रश्न नंबर
how many नाटक nakhetra are there in every rashi? How many nakshatras are there in every rashi? Option A 2, option B 3, option B 2.25, option D 2.5. Option A 2, option B 3, option C 2.25, option D 2.5. तर्हि समुचितम् उत्तरम् अत्र भवति option C 2.25. How many nakhetras? 2.25 nakhetras are there in the every rashi. तथैव which is the oldest school of Indian philosophy? Person number 17. Which is the oldest school of Indian philosophy? 3 option A न्याय, option B सांख्य, option C योग, option D वैशेषिक. ऑप्शन ए न्याय, ऑप्शन बी सांख्य, ऑप्शन सी योग, ऑप्शन डी वैशेषिक. तर्हि समुचितम् उत्तरम् अत्र वर्तते ऑप्शन बी सांख्य तु पुरातनः दर्शनः अस्ति. पुरातनं दर्शनं, दर्शनशास्त्र तु पुरातनः सांख्य दर्शनः. तथैव प्रश्न नंबर 18 अस्ति which of the following are the known as Sabdasans? Which of the following are known as Swadorsans? Diacritical mark लिखितमस्ति. Which of the following are known as Swadorsans? सुदर्शनस. तर्हि ऑप्शन ए कारभाक जैन बौद्ध अद्वैत न्याय मीमांसा. ऑप्शन सी कारभाक न्याय जैन बौद्ध सांख्य योग. ऑप्शन सी व्याकरण न्याय वैशेषिक मीमांसा वेदांत जैन. ऑप्शन डी सांख्य योग मीमांसा वेदांत न्याय वैशेषिक. which of the following are known as the सदर्शनस? तर्हि समुचितम् उत्तरं वयं वक्तुम् अत्र स्वीकर्तुं शक्नुमः. ऑप्शन डी सांख्य योग मीमांसा वेदांत न्याय वैशेषिक. सांख्य योग मीमांसा वेदांत न्याय वैशेषिक. 1 2 3 4 5 आस्तिकाः दर्शनाः सन्ति. 1 2 3 4 5 षड् दर्शनाः. Person number 19. Which of the following is not a name of compound? Which of the following is not a name of compound? Option A तत्पुरुषः, option B असामर्थः, ऑप्शन सी कर्मधारय, ऑप्शन डी अभिहित भाव अवयी भाव क्षमताम् अवयी भाव. तर्हि समुचितम् उत्तरं which of the following is not name of compound. तर्हि समुचितम् उत्तरम् अत्र वयं स्वीकुर्मः ऑप्शन बी असमर्थः. एतत्तु कंपाउंड मध्ये न आगच्छति. तत्रैव समास मध्ये तत्पुरुषः कर्मधारय तथैव अवयीभावः आगमिष्यन्ति. अतः असमर्थः तु भिन्न एव. पर्सन नंबर 20 पश्यतु. एतत् पर्सन तु सर्वत्र एव आगच्छति. ऑप्शन महाभारते कस्मिन् पर्वाणि श्रीमद्भगवद्गीता उपलभ्यन्ते? महाभारते कस्मिन् पर्वाणि श्रीमद्भगवद्गीता उपलभ्यन्ते? ऑप्शन ए वन पर्वाणि, ऑप्शन बी अनुशासन पर्वाणि, ऑप्शन सी भीष्म पर्वाणि, ऑप्शन डी सभा पर्वाणि. सर्वे जानन्ति एव महाभारतस्य भीष्म पर्वणि एव श्रीमद्भगवद्गीता एव स्वीकृतः. तर्हि ऑप्शन सी समुचितम् उत्तरम्. तथैव प्रश्न नंबर अस्ति
एकविंशति 21 वर्णानाम् अतिशयति सन्निधि क भवति वर्णानाम् अतिशयति सयितः सन्निधि कः भवति ऑप्शन ए संयोग ऑप्शन बी संहिता ऑप्शन बी संयुक्ताक्षरम ऑप्शन डी प्रत्याहार ऑप्शन ए संयोग ऑप्शन बी संहिता ऑप्शन सी संयुक्तकारम ऑप्शन बी प्रत्याहार तर्हि समुचितम् उत्तरम् अत्र वयं स्वीकुर्मः ऑप्शन बी संहिता वर्णनम् अतिशयित सन्निधि का भवति संहिता भवति द्वाविंशतिः 22% नंबर जति हस्ति तदनन्तर जन्न हि अस्ति न तत् कच्चित् इति उक्ति कस्य ग्रन्थस्य विषये प्रसिद्धा सर्वे जानन्ति एव ऑप्शन ए वेदस्य ऑप्शन बी रामायणस्य ऑप्शन सी महाभारतस्य ऑप्शन डी श्रीमद्भगवद्गीता भगवतस्य तर्हि ऑप्शन सी समुचितम् उत्तरम् यदि अस्ति तदनन्तरं जन्यः अस्ति न तत्रो क्वचित् इयम् उक्ति महाभारतस्य 23% number which of the following is the आस्तिक हिंदू दर्शनः which of the following is an आस्तिक हिंदू दर्शनः एतेषु कः एव आस्तिक दर्शन हिंदू दर्शन ऑप्शन ए बुद्ध ऑप्शन बी जैन ऑप्शन बी चार्वाक ऑप्शन डी वैशेषिक तर्हि ऑप्शन डी समुचितम् उत्तरं वैशेषिक प्रश्न नंबर पश्यन्तु 24 8 mantras matra ganas in chanda shastra do 8 matra ganas in chanda shastra ऑप्शन ए ज म त र जा भो ल न ऑप्शन बी म ता रो जा भो न सो ल ऑप्शन सी म र जा या जा तो भ न स ऑप्शन डी या म जा भो न स ल गो तर्हि समुचितम् उत्तरं द 8 मात्रा गणस् इन छन्दशास्त्र समुचितम् उत्तरं तु ऑप्शन सी मा रा या जा तो भा न सा स मा रो या जा तो भा न स अरे प्रश्नं पश्यामः प्रश्न नंबर 25 अस्ति यदि सः नास्ति कैन बी स्लिपेड आज द एक्सप्रेशन यदि हे नास्ति कैन बी स्लिपेड महाभारतात ऑप्शन ए याद ही नास्ति न अस्ति ऑप्शन बी यदि हाँ आस्ति ऑप्शन सी यदि ख नास्ति ऑप्शन डी नन ऑफ द एबव द एक्सप्रेशन यदि नास्ति कैन बी स्लिपेड ऑप्शन वयम् उत्तर रूपेण यदि याद ही न अस्ति समुचितम् उत्तरम् यदि याद ही न अस्ति कदा कदा स्लिप भवति एव अस्मिन् विषये वदति एव कदा कदा जनाः तथैव वदन्ति इति प्रश्न नंबर 26 हाउ मेनी पदार्थ आर द वैशेषिक ontology how many पदार्थ they are in वैशेषिक ontology ऑप्शन ए 24 ऑप्शन बी 5 ऑप्शन सी 7 ऑप्शन डी 17 तर्हि समुचितम् उत्तरम् ऑप्शन सी सप्तपदार्थाः समुचितम् उत्तरम्
Question number 27. Udata, Anudata, and Sarito are the types of dash. Udata, Anudata, and Sarita are the types of dash. Option A, Varnas. Option B, conjuncts. Option C, Vyanjana. Option D, Sarva. Swara. Sar. Option A, Varnas. Option B, conjunct. Option C, व्यंजना. Option B, स्वरा. तर्हि उदात अनुदातः तु सर्वे जानन्ति एव सरः. ऑप्शन डी समुचितम् उत्तरम्. तथैव प्रश्न नंबर 'पाणि का व्यायाम वाक्य इज ए डैश. ऑप्शन ए प्रमाण. ऑप्शन बी तर्क. ऑप्शन सी प्रोसेस ऑफ अनुमान. डी कलेक्शन ऑफ 5 लिम्बोस. तर्हि समुचितम् उत्तरम् अत्र ऑप्शन सी प्रोसेस ऑफ द अनुमान. Question number 29. Which of the following is not authored by Kalidasa? Which of the following is not authored by Kalidasa? तर्हि ऑप्शन ए कादंबरी. ऑप्शन बी अभिज्ञान शाकुंतलम. ऑप्शन सी मेघदूतम. ऑप्शन सी विक्रम उर्वश्यम. तर्हि सर्वे जानन्ति एव अभिज्ञानं शाकुंतलम मेघदूतम विक्रम उर्वश्यम तु एतत्तु महाकवि कालिदासस्य कृतयः सन्ति, परन्तु ऑप्शन ए नास्ति. तर्हि कादंबरी द नॉट ऑफ अथर्व बाय कालिदास. Question number 30. Which of the following disciplines developed a technical language to facilitate the unambiguous discourse among the philosophers? Option A व्याकरण. Option B नव्य न्याय. Option C मीमांसा. Option D न्याय. तर्हि समुचितम् उत्तरम् अत्र भवति नव्य न्याय. Disciplines developed a technical language to facilitate the unambiguous discourse among the philosophers. Option D समुचितम् उत्तरम् अत्र वर्तते. The causative nijanta of the following sentence बालकः फलं खादति is dash. The causative nijanta of the following sentence बालकः फलं खादति is dash. विकल्पः पश्यामः. चत्वारः विकल्पाः सन्ति अत्र. ऑप्शन ए माता बालकं फलं खादयति. ऑप्शन बी माता बालकेन फलं खादयति. ऑप्शन सी माता बालकाय फलं खादयति. ऑप्शन डी माता बालकं फलं खादयति. समुचितम् उत्तरम् अत्र वयं स्वीकुर्मः. समुचितम् उत्तरम् अत्र भवति निजन्तः अस्ति. तो बालकं फलं खादति. अत्र ऑप्शन ए समुचितम् उत्तरम्. माता बालकं फलं खादयति. Question number 32. The correct match between the following तत्रैव विकल्पाः सन्ति. तत्र समुचितं रेखाङ्कितम् एव मेलनं करणीयम्. अत्र पश्यन्तु value of r अस्ति. value of r अस्ति 32.
value of R माध्य माधव्य ग्रिगोरियो सीरीज तथैव पीलस इक्वलेशंस तत्र पश्यन्तु ऑप्शन सी समुचितम् उत्तरम् पीलस इक्वलेशन टू ऑप्शन भास्कराचार्य पीलस इक्वलेशन इक्वालेशन इक्वेशन क्षम्यतां भास्कराचार्यस्य तथैव डी ब्रोजेन्सेन्कोसी ऑप्शन बी पिंगलस्य स्क्वायर रूट ऑफ 2 डी सुलभ सूत्र डी तर्हि ऑप्शन सी समुचितम् उत्तरम् अत्र वयं स्वीकर्तुं शक्नुमः महत्वपूर्णं प्रश्नम् अस्ति कदा कदा इतः अपि प्रश्नम् आगच्छति अशक्यस्य शिलालेखे कस्यां लिप्याम् उपलब्धः अशक्यस्य शिलालेखे कस्यां लिप्याम् उपलब्धः ऑप्शन ई शारदा ऑप्शन बी ब्राह्मी ऑप्शन सी नगारी ऑप्शन सी सिन्धुलिपि सर्वे जानन्ति एव अशक्यस्य शिलालेखाः ब्राह्मी लिप्यामेव उपलब्धः प्रश्न नंबर 34 निम्नलिखितेषु युग्मेषु किं युग्मम् अनुचितम् निम्नलिखितेषु युग्मेषु किं युग्मम् अनुचितम् ऑप्शन ए कुंभ कुंभकारः ऑप्शन बी माला मालाकारः ऑप्शन बी लोहो लहकारः ऑप्शन डी पत्रम पत्रकारः समुचितम् उत्तरम् अत्र वयं पश्यन्तु 30 पर पत्रम पत्रकार तु समुचितम् उत्तरम् निम्नलिखित युग्मेषु किं युग्मम् अनुचितम् उचितं नास्तिमेव पत्रं तु पत्रकारः पत्रम् इत्युक्ते पर्णं पत्रकारः इत्युक्ते ये एव लिखन्ति अतः तदेव समुचितम् उत्तरं नास्ति विकल्पेषु भिन्न एव अस्ति संस्कृत दिवसः कदा आचर्यते संस्कृत दिवसः कदा पालनं भवति ऑप्शन ए चैत्र प्रतिपदी ऑप्शन बी शरद पूर्णिमायां ऑप्शन सी श्रावण पूर्णिमायां ऑप्शन डी कार्तिक पूर्णिमायां तर्हि समुचितम् उत्तरम् अत्र भवति सर्वे जानन्ति एव श्रावण पूर्णिमायाम् एव पालनं भवति संस्कृत दिवसस्य 36 अस्ति अंको नाटकं मण्डलं कुत्र अस्ति ऑप्शन ए राज्यम ऑप्शन बी ऋग्वेद ऑप्शन सी रामायणम ऑप्शन डी पुराणम तर्हि समुचितम् उत्तरम् अत्र भवति ऑप्शन बी ऑप्शन बी समुचितम् उत्तरम् 37 रामं नमामि इत्यत्र नमामि इति पदं नमस् इति पदेन यदि परिवर्तितं भवति तर्हि रामं नमामि इत्यत्र नमामि इति पदस्य पदं नमस् इति पदेन यदि परिवर्तितं भवति तर्हि ऑप्शन ए रामं नमः रामाय नमः ऑप्शन सी रामे नमः ऑप्शन डी रामं नमेयम् तर्हि समुचितम् उत्तरम् अत्र भवति ऑप्शन बी रामाय नमः प्रश्न नंबर 38 इंद्रस्य पर्यायवाची शब्दः कः इंद्रस्य पर्यायवाची शब्दः का ऑप्शन है विद्वान ऑप्शन बी राकेशः ऑप्शन सी सचिवतिः ऑप्शन डी अमरः तर्हि सर्वे जानन्ति एव इन्द्रसूक्तः एव सूक्तात् एव अयं प्रश्नः आगच्छति ऑप्शन सी समुचितम् उत्तरं सचिवतिः 39 उत्स्थानम् इत्यत्र सन्धौ सति कः प्रयोग साधु उत्स्थानम् इत्यत्र सन्धौ सति कः प्रयोग साधु ऑप्शन ए उत्स्थानम् ऑप्शन बी उत्थानम् ऑप्शन सी उत्थोस्थानम् ऑप्शन डी उत्स्थानम् तर्हि समुचितम् उत्तरम् अत्र भवति ऑप्शन बी उत्थानम् ऑप्शन बी समुचितम् उत्तरम् प्रश्न नंबर 40 ऋतुसंहारस्य कर्ता ऋतुसंहारस्य कर्ता ऑप्शन ए माघ दण्डीं श्रीहर्ष सर्वे जानन्ति ऑप्शन डी कालिदास
ब्राह्मणस्य दीज इति व्यवहार केन कारणेन क्रियते? प्रश्न नंबर 41। ब्राह्मणस्य दीज इति व्यवहार केन कारणेन क्रियते? ऑप्शन ए स यज्ञं करति इति, स उपनीतः इति, सो आदरणीय इति भवति, स अध्ययनं करति इति। समुचितम् उत्तरम् अत्र भवति सो उपनीतः इति। उपनयन संस्कार भवति उपनीतः इति। ब्राह्मणस्य द्विज इति व्यवहार केन कारणेन सः उपनीतः इति। ऑप्शन बी तु समुचितम् उत्तरम्। प्रश्न नंबर 42 पश्यामः। Which of the following is not a गद्य काव्यम्? एतेषु किमेव गद्य काव्यं नास्ति? ऑप्शन ए कादम्बरी, ऑप्शन बी वासवदत्ता, ऑप्शन बी अवंती सुंदर कथा, ऑप्शन डी दशकुमार चरितम्। सर्वे जानन्ति एव ऑप्शन सी अवंती सुंदरी कथा। अवंती सुंदरी कथा एतत्तु गद्य काव्य नास्ति। प्रश्न नंबर 43। Which of the following is not a name of the Metar Chandas? Which of the following is not a name of the Metar Chandas? ऑप्शन ए गायत्री, ऑप्शन बी सावित्री, ऑप्शन सी मंत्राक्रांत, ऑप्शन डी वसंत तिलका। तर्हि सर्वे जानन्ति एव सावित्री एव नास्ति इति। ऑप्शन बी समुचितम् उत्तरम्। Which is the author of नाट्य शास्त्र? Which is the author of नाट्य शास्त्र? ऑप्शन ए भरत, ऑप्शन बी भास, ऑप्शन सी कालिदास, ऑप्शन डी अभिनव गुप्ता। तर्हि सर्वे जानन्ति एव भरत इज द author of नाट्यशास्त्र। ऑप्शन ए। 45। Who is the wrote अर्थशास्त्र? केन लिखितम् अर्थशास्त्र? ऑप्शन ए कामान्दकः, ऑप्शन बी अमर्त्य, ऑप्शन डी कौटिल्य, ऑप्शन डी बृहस्पति। तर्हि समुचितम् उत्तरं कौटिल्यस्य अर्थशास्त्रम्। ऑप्शन सी समुचितम् उत्तरम्। प्रश्न 46। Which of the following is not related Ayurveda? Which of the following is not related to Ayurveda? ऑप्शन बी चक्र दत्ता, ऑप्शन बी भृगु संहिता, ऑप्शन सी अगर्तनकारः, ऑप्शन डी अष्टनाग धर्म्य, अष्टनागर दायम्। डिकेटिकल मार्क आंग्ल भाषायाम् अस्ति एवं उच्चारण एव सम्यक् न आगच्छति। व्हिच ऑफ फॉलोइंग इज नॉट आयुर्वेदः? एतेषु आयुर्वेदेन सह कस्य सम्बन्धः नास्ति इति प्रश्नः। तर्हि समुचितम् उत्तरं तु भृगु संहिता एव नास्ति। ऑप्शन बी। 47। गकारस्य उच्चारणं स्थानं किम्? गकारस्य उच्चारणं स्थानं किम्? तर्हि अकुह विसर्जनीयं काण्ठम् इत्युच्चारणं तालुरुटुलसनं मूर्धा। तर्हि अकुह विसर्जनीयानां कण्ठः। 47 ऑप्शन ए समुचितम् उत्तरम्। तथा प्रश्न नंबर पश्यन्तु 48। Nandi is the part of dash. Nandi is the part of dash. ऑप्शन ए सम्मी गीता, हरि कथा, ऑप्शन बी नाटक, ऑप्शन बी नाट्य। तर्हि समुचितम् उत्तरम् अत्र भवति ऑप्शन सी नाटक। नान्दी पाठ भवति नाटके। 49 प्रश्न। Which of the following is not a काव्य गुण? Which of the following is not a काव्य गुण? ऑप्शन ए प्रसाद, ऑप्शन बी माधुर्य, ऑप्शन सी
कषाय ऑप्शन बी ओजो तर्हि समुचितं कषाय तु नास्ति एव काव्यगुणं नास्ति अतः ऑप्शन सी समुचितम् उत्तरम् प्रकृति and the purusha concept is discussed in dash प्रकृति पुरुषः विषय तो सर्वे जानन्ति एव सांख्य दर्शने ऑप्शन बी समुचितम् उत्तरम् who who wrote नीति शतकम् who wrote नीति शतकम् ऑप्शन ए पतंजलि ऑप्शन बी भर्तृहरि ऑप्शन बी कात्यायन कात्यायन गौतम तर्हि समुचितम् उत्तरं सर्वे जानन्ति एव ऑप्शन ए भर्तृहरि the author of लीलावती is dash the author of लीलावती तो समुचितम् उत्तरम् अत्र भवति भास्कराचार्य भवति लीलावत्याः एव रचनाकारः शुल्बसूत्र कंटेंट्स 53 प्रश्नपत्रं पश्यन्तु सर्वे शुल्बसूत्र कंटेंट्स dash 53 ऑप्शन डी समुचितम् उत्तरं तु सर्वे एव पाइथागोरेन ट्रिपल्स formula for the root to producer of the square a circle एतत्तु त्रयमेव समुचितं शुल्बसूत्रस्य कंटेंट्स पश्यन्तु संस्कृते किं नास्ति वा संस्कृत तु मैथमेटिक्स अस्ति विज्ञानम् अस्ति संस्कृत भवति सर्वेषां भाषाणां जननी सर्वेषां विज्ञानानाम् अपि मूलः तत्रैव पश्यन्तु अत्र मैथमेटिकल विषये कियत् वर्णना अस्ति पुनः न तु केवलं मैथमेटिकल अपि तु प्लास्टिक सर्जरी पुनः चिकित्सा पद्धति पुरातनः मनुस्मृतौ तु इंडियन कॉन्स्टिट्यूशन अस्ति अतः संस्कृतस्य प्रासंगिकता भारते वैदिककालात् आरभ्य इदानीं पर्यन्तम् अस्ति अतः संस्कृत छात्राः एतेषाम् व्यवहारं कृत्वा एव अग्रे गन्तुं पारयन्ति सहजतेन प्रश्न नंबर 54 द 6 वेदांगस आर डैश षड् वेदांग के सन्ति तर्हि समुचितम् उत्तरम् अत्र वयं पश्यामः शिक्षा व्याकरण छन्द निरुक्त ज्योतिष कल्प एतत्तु समुचितम् उत्तरम् तथैव पश्यामः 55 गीतेषु समाख्याः इति एक्सप्रेशन ऑफ इज रिलेटेड व्हिच वेदाः गीतेषु समाख्याः सर्वे जानन्ति एव सामवेदे एव गीतगानं विषये एव अस्ति 55 सी समुचितम् उत्तरम् गायत्री मंत्र इज कंटेंट इन डैश गायत्री मंत्र कुत्र अस्ति तर्हि समुचितम् उत्तरं गायत्री मंत्र कुत्र अस्ति ऋग्वेदे गायत्री मंत्र अस्ति ऋग्वेदे literal meaning of the words vedas literal meaning साहित्य को किं भवति एव तस्य अर्थः किं literal meaning of वेदा तर्हि knowledge truth infinity all the above तर्हि समुचितम् उत्तरम् all the above knowledge अपि truth अपि infinity अपि author another name of vedanta is the सर्वे जानन्ति वेदान्त वेदस्य अन्त समये एव सर्वसाम् एवं अन्तिम समये रचना इति कारणेन वेदस्य अन्ते एव रचना इति कारणेन वेदान्त उपनिषदः ऑप्शन बी समुचितम् उत्तरम् उपनिषदः उपनिषद ऑप्शन बी उपनिषद नेम फॉर वेदांत 59 which veda contains I means describing describing the origin of universe सर्वे जानन्ति एव ऑप्शन डी ऋग्वेद तत्रैव पृथिव्याः एव सृष्टिः कथम् अभवत् तस्मिन् विषये विश्वस्य एव सृष्टिं कथम् अभवत् इति ऋग्वेदे वर्णितम् अस्ति पृथिवी सूक्ते एव
Question number 60. The famous dialogue between the Nachiketa and Jama is written. सर्वे जानन्ति एव जमो नचिकेता उपाख्यानं तु पुनः पुनः वदामि कठोपनिषदि ऑप्शन सी समुचितम् उत्तरम् तथैव प्रश्न नंबर 61 प्रश्न नंबर पश्यामः which of the following primarily deals with the construction of sacrifice alerts. Which the following of the primarily deals with the construction of the sacrifice alerts? Option A मीमांसा शास्त्रम, option B धर्मशास्त्रम, option C शुल्बसूत्रम, गार्ह्यस्य सूत्रम. तर्हि समुचितमुत्तरं किम् अत्र भवति 61 ऑप्शन सी शुल्बसूत्रम तत्र primarily deals of the construction of the sacrifice वर्णितमस्ति तत्र. 62 on how many Upanishad Adi Shankarasya wrote commentaries. आदि शंकराचार्यस्य मतानुसारं 10 एव प्रश्न उपनिषदः सन्ति तत्र ऑप्शन डी समुचितम् उत्तरम्. ईशकेन कठप्रश्न मुण्डमाण्डूक्य ऐत्रेय तैत्तिरीय छान्दोग्य बृहदारण्यके 10. ऑप्शन डी समुचितम् उत्तरम्. 63 from which the Upanishad the imbel of the Indian has taken the sentence of the Satyameva Jayate. From the which the Upanishad the imbel of the Indian has taken the sentence Satyameva Jayate kutra kasmin Upanishadi वर्णितम् अस्ति इति प्रश्नः. 63 प्रश्नस्य उत्तरं भवति ऑप्शन बी मुण्डुक उपनिषद वर्णितम् अस्ति सत्यमेव जयते. प्रश्न नंबर पश्यामः 64. Vedas are known as Shruti because they are passed from the one generation to other orally. The statement is true. Only first part of the statement is true. Only second part of the statement is true. Cannot say. तर्हि समुचितम् उत्तरं Vedas are known as Shruti because it are passed from the generation to other orally. तर्हि समुचितम् उत्तरं 64 अत्र पश्यामः. समुचितम् उत्तरं to statement is truth. सत्यमेव. 65 अस्ति. Who among the following did not write a commentary on Gita? कः एव एतेषु लिखितं न लिखितः गीतायाः उपरि एव कमेंट न दत्तवान्? श्री अरविंद, अनिश्चित बसंती, गोपाल कृष्ण गोखेल, बाल गंगाधर तिलक. तर्हि समुचितम् उत्तरम् अत्र 65 ऑप्शन सी गोपाल कृष्ण गोखले. श्री अरविंद तु दत्तवान्, अनिबसंत अपि दत्तवान्, बाल गंगाधर अपि दत्तवान्. ठीक है, गोपाल कृष्ण गोखले एव न दत्तवान् कमेंट्री. कियत् पर्यन्तं जातम् अस्माकम्. अरे किम् अभवत् भो. अनन्तरम् आगमिष्यति प्रायः प्रश्न पुराणम् आधारीकृत्य 66 अस्ति. द टोटल नंबर ऑफ पुराणास् आर टोटल नंबर ऑफ पुराण 18 पुराण. सर्वे जानन्ति एव किं किं न मदयं भदयं परत्रयं वचतुष्टयं अनापलिङ्गकुष्कानि पुराणानि प्रचक्ष्यते. तर्हि समुचितम् उत्तरम् 18 पुराण. म्याद फॉलोइंग मैच एतेषां मध्ये एव संयोगं करोतु इति आशयः प्रश्नः अस्ति. समुचितम् उत्तरं वयं मेलनं कुर्मः. पश्यन्तु अत्रैव प्रथमः प्रश्नः एव प्रथम विकल्पः एव समुचितम्. ए ऑप्शन ए रामानुजाचार्य तु एव
विशिष्ट अद्वैत तथैव माधवाचार्य माधवाचार्य तु द्वैत फिलॉसफी, शंकराचार्य अद्वैत फिलॉसफी एवं मेलनं भवति। अतः समुचितम् उत्तरं भवति ऑप्शन ए। तथैव पश्यामः 68 question number. Who among the following was considered to be the first successor of the Stridhana? Who among the following was considered to be the first successor of the Stridhana? Stridhana. Option A mother-in-law, option B mother, option C daughter-in-law, option D daughter. समुचितम् उत्तरं सर्वे जानन्ति एव। ऑप्शन किं भवति वा? ऑप्शन बी। ऑप्शन बी किं who among the following was considered to be the first successor? ऑप्शन डी समुचितम् उत्तरम् daughter. Which of the following 69 which of the following are the means of valid cognitions prama? तर्हि समुचितम् उत्तरं बी भवति प्रत्यक्षो अनुमान उपमान शब्द। प्रत्यक्षो अनुमान उपमान शब्द following are the means of valid cognitions प्रमाय किं भवति प्रत्यक्षो अनुमान क्षमतां प्रत्यक्षो अनुमान उपमान शब्द बी समुचितम् उत्तरम्। तथैव 70 प्रश्न पश्यामः। The 7 basics of notes of in a musical correspondence in the sound of produced by the following birds are the animals sequentially. तर्हि समुचितम् उत्तरं प्रति गमिष्यामः एव समयः स्वल्पमेव। 70 बी मयूरः, काटकः, छागः, कोरुणिचः, ककीलः, मंडूकः, गजः। एतत्तु एव 7 basics in music corresponds of the sound produced animals. के न मयूरः, काटकः, छागः, कोरुणीच, ककील, मंडूक, गजः। तथैव 71 प्रश्नः अस्ति। तत्रैव पश्यामः 75 places of the articulations of the sound in mouth. 5 places of the articulations of the sound in our mouth. बी कंठ तालु नासिका दंत अष्ट मूर्धा। ऑप्शन बी समुचितम् उत्तरम् कंठ तालु नासिका दंत अष्ट मूर्धा। 72 which of the following Sanskrit texts are said to have the first English translation? Which of the following Sanskrit texts said to the first ever English translation? तर्हि समुचितम् उत्तरम् ऑप्शन बी शाकुन्तलं प्रथमतः ट्रांसलेशन भवति एव अभवत् एव आंग्ल भाषायां वा अन्य भाषायां वा विथ द फॉलोइंग संस्कृत टेक्स्ट एट द फर्स्ट इंग्लिश ट्रांसलेशन आंग्ल भाषायां वा ऑप्शन बी समुचितम् उत्तरम्। व्हाट डज इट मीन टू बी cognate forms? What does mean by the cognate forms? तर्हि समुचितम् उत्तरं प्रति गच्छामः।
ऑप्शन सी having the same linguistic derivation. ऑप्शन सी having the same linguistic derivation. 74 प्रश्न अस्ति तत्र पश्यन्तु पंचमहायज्ञेषु अयं न परिगणितः गणितः पंचमहायज्ञेषु अयं न परिगणितः ब्रह्मयज्ञ गीतायै यज्ञ पितृयज्ञ देवयज्ञ सर्वे जानन्ति एव गीतायज्ञ एव नास्ति एव पदपाठः डैश ये अपौरुषेय पौरुषेय अभय रूपः अनुभय रूपः तर्हि समुचितम् उत्तरम् ऑप्शन बी पदपाठ तु पौरुषेयः 76 पदशास्त्रं नाम किम् पदशास्त्रं नाम किम् न्यायशास्त्रं प्रतिसाख्यं निरुक्तं व्याकरणं तर्हि समुचितम् उत्तरं पदशास्त्रं नाम व्याकरणम् ऑप्शन डी समुचितम् उत्तरम् अत्र समस्या भवति ऑप्शन डी पदशास्त्र नाम व्याकरणशास्त्र पदशास्त्र प्रश्न नंबर 77 पश्यामः सवर्णं तुल्यान्त तुल्यास्य प्रयत्नं सवर्णं 76 ए भी तुल्यास्य प्रयत्नं सवर्णं संहिता परसन्निकर्ष संहिता वृद्धि वृद्धिरादेश प्रातिपादिकम् अर्थवत् धातु प्रत्ययं प्रातिपादिकं तु संज्ञायाम् संज्ञा सूत्राणि सन्ति 77 समुचितम् उत्तरं भवति सी ए आई भी सवर्णं पश्यन्तु प्रवर्ति प्रश्नः आगमिष्यति पंचमी तत्पुरुष उदाहरणं किम् पंचमी तत्पुरुष उदाहरणं किम् ऑप्शन ए ग्रामतः ऑप्शन बी चौरभयम् ऑप्शन सी कृष्णसर्प ऑप्शन डी राजपुरुषः ऑप्शन ए ग्रामतः ऑप्शन बी चौरभयम् ऑप्शन सी कृष्णसर्प ऑप्शन राजपुरुषः तर्हि समुचितम् उत्तरम् ऑप्शन बी पंचमी तत्पुरुष चौरभयम् पूर्वमीमांसा शास्त्र अपर नाम किम् पूर्वमीमांसा शास्त्रस्य अपर नाम किम् पदशास्त्रं वाक्यशास्त्रं मोक्षशास्त्रं प्रमाणशास्त्रं तर्हि समुचितम् उत्तरं 79 ऑप्शन बी वाक्यशास्त्रम् ऑप्शन बी समुचितम् उत्तरम् पूर्वमीमांसा शास्त्रस्य अपरं वाक्यशास्त्रम् अत्र पश्यन्तु तथैव identify the order of upayas identify the order of the upayas समुचितम् उत्तरं विकल्पसु वयं स्वीकुर्मः इति सी अस्ति साम दान भेद दंड साम धन दान भेद दंड समुचितम् इन्फिनिटिव ऑफ द उपायस साम दान भेद दंड ऑप्शन सी समुचितम् उत्तरम् यक्ष प्रश्न कस्मिन् पर्वणि वर्तन्ते यक्ष प्रश्नः कस्मिन् पर्वणि वर्तन्ते सर्वे जानन्ति एव मौसिल पर्वणि भीष्म पर्वणि शान्ति पर्वणि डी वन पर्वणि समुचितम् उत्तरं डी वन पर्वणि वन पर्वणि तु यक्ष प्रश्नाः सन्ति 82 what was the script of used to rock inscription what was the script of used to rock inscription the पथार अभिलेख शिला अभिलेखः अस्ति तर्हि 82 समुचितम् उत्तरं वयम् अत्र पश्यामः ऑप्शन सी ब्राह्मी लिपि शिलालेखः एव तत्र समुचितम् उत्तरं वयं स्वीकुर्मः ब्राह्मी लिपि 83 who authored the book a new approach to the Veda who authored the book a new approach to the Vedas 83 समुचितम् उत्तरं रूपेण वयं स्वीकुर्मः विकल्पेषु ऑप्शन ए कामसर्या ऑप्शन ए समुचितम् उत्तरम् 82 who said this एक रस करुणा एव
सर्वे जानन्ति एव भवभूति एव एकरस करुण एव स्वीकरोति उत्तर रामचरितात् भवभूति ऑप्शन डी समुचितम उत्तर 85 in the which of the following words you find the verbal root सद्रुल तर्हि समुचितम उत्तरं वयं स्वीकुर्मः 85 सी सामवेदः किमत्र अस्ति क्षम्यताम् 85 in which the following words find the verbal root option C उपनिषद नैषद्य सूक्त आप्रच इन डैश नैषद्य सूक्त 86 प्रश्न अस्ति नैषद्य सूक्त आप्रच इन डैश 86 ऑप्शन ए नैषद्य सूक्त तु ऋग्वेदे अस्ति 87 आत्मायो नमः इति वैदिक प्रयोगस्य लौकिक रूपं किम् आत्मायो नमः इति वैदिक प्रयोगस्य लौकिक रूपं किम् तर्हि आत्मैः नमः आत्मनये नमः आत्मस्य नमः आत्मनः नमः समुचितम् उत्तरम् अत्र वयं स्वीकुर्मः समुचितम् उत्तरम् 80 आत्मेन नमः बि समुचितम् उत्तरम् तथैव Who is the author of the अलंकार सर्वस्य रचनाकारः कः इति प्रश्न तर्हि रुय्यकः तु समुचितं वद रुय्यकस्य एव अलंकार सर्वस्य 89 अस्ति Who is the translator उपनिषद श्री सात ई अकबर in Persian Who translated the Upanishad Sar-e-Akbar in Persian? Persian language मध्ये कहा है translation Upanishad से करते इति option B समुचितम् उत्तरं दारासिख प्रश्न नंबर 90 अस्ति कर्णभारस्य कर्ता सर्वे जानन्ति एव कर्णभारस्य कर्ता एव भाषा समुचितम् उत्तरम् ऑप्शन बी तथैव 91 प्रश्नं पश्यामः which one of the following text does not belong the category of the other three signify the Vedic corpus of texts तर्हि समुचितम् उत्तरं रूपेण वयं स्वीकुर्मः अत्रैव ऑप्शन ए एव समुचितम् उत्तरं धर्मसूत्र प्रश्न नंबर 92 अस्ति the following are the some among of the key concept of the ancient Indian belief system mark the right answer from the key code of Bila तर्हि अतएव की अस्ति पश्यामः क्रमः अस्ति अत्र पश्यन्तु धर्म कर्म मख्य धर्म कर्म संसार मख्य धर्म कर्म संसार मख्य तर्हि समुचितं डी ऑप्शन एव समुचितम् तत्र मेलनम् अस्ति मेलनम् एव भवति एव अहं तु तथैव मेलनं प्रथमं करोमि किं विलम्बः 1 घण्टा अभवत् अतः समस्या भवति अपलोड मध्ये 93 Using the key of the given match of the following the socio-economic terms column A with their meaning column B. तर्हि 93 अस्ति ऑप्शन समुचितम् उत्तरं तु C एव पश्यन्तु अत्र W keen based community for Jaina तथैव X merchant
gold, sarini. Y, slave labors, dasa, chief priest, पुरोहित एवं मेलनं भवति सर्वे जानन्ति एव एतस्यापि महत्वपूर्ण 94 the social hierarchy of the described in the early Buddhist Nikaya text was follows. The social hierarchy as described in the early Buddhist Nikaya text was the following. Option A, percent Kautilya Brahmana Vesa Sudha Khatya Vamna Vesa Sudha आंग्ल भाषा तो कंठ न आगच्छति संस्कृत अभ्यास इति कारणेन तर्हि समुचितम् उत्तरम् ऑप्शन ए 95% पश्यन्तु which one of the following is not a sharir dasa according to Ayurveda. Which of the following is not a sharir dasa according to Ayurveda? तर्हि समुचितम् उत्तरं वयं स्वीकुर्मः अत्र कृता ऑप्शन बी 96 उत्तर पाठ and Dakhina Patha were the terms used as Arthashastra to describe. Uttar Patha, Dakhina Patha were the terms used in the Arthashastra to describe. 96. Option D. Samuchitam Uttaram. Overland trade routes. Overland trade routes. 97 which one the following scholars of the ancient scientific knowledge is not the categories of other three 97 तत्र समुचितम् उत्तरं सी भवति ब्राह्मी हीरा ब्राह्मी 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 नैव उच्यते बी आभार भारमः मिहिर बराहमिहिर हाँ बराहमिहिर डायक्रिटिकल मार्क अस्ति अतः पठन समस्या बराहमिहिर तो समुचितम् एव कुत्र गता वा तथैव 98% तत्रैव use the key card of the given the match of the following elements state the in a column A column with their meaning column B मेलनं कुर्वन्तु column A कौस्तुभ खस्तम्भ इति तत्रैव सूचना अस्ति तर्हि उत्तरं प्रति गच्छामः 98 अतएव पश्यन्तु मैत्र आरि मित्र आरि तत्तु एव W मध्ये एन्मी एक्स पश्यन्तु अत्र आर्मी सेना इति उच्यते ट्रेजरी कसा इति उच्यते ट्रेजरी कसा इति उच्यते थर्ड कैपिटल सिटी दुर्ग इति उच्यते कौटिल्य अर्थशास्त्रस्य महत्वपूर्ण अस्ति
तर्हि समुचितम् उत्तरं सी सी। एतत्तु एव ज्ञानम् आवश्यकं कौटिल्य अर्थशास्त्रे। The term used to be describe ancient kinds was dash. 99 समुचितम् उत्तरम् ऑप्शन बी कर्षपण कर्षपण कार्षपण। Which one of the following is does not belong the category of the other three the signify the Vedic rituals? तर्हि समुचितम् उत्तरं वयम् अत्र स्वीकुर्मः ऑप्शन सी विधाता। अन्य तु एव सर्वे सन्ति वाजपेय राजसूय अश्वमेध इति यज्ञाः सन्ति वेदे परन्तु विधात इति नैव दृश्यते तत्र। तर्हि एतदेव प्रश्नपत्रम् आसीत् हैदराबाद विश्वविद्यालयस्य एव 2019 प्रवेशिका परीक्षायाः। अहं चिन्तयामि सर्वेषाम् एतत् प्रश्नपत्रमेव उपयोगी वर्तते। अस्तु विरमामि। जयतु संस्कृतं जयतु भारतं वन्दे संस्कृतं मातरम्। जय जगन्नाथ।